నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం సుస్వాగతం శత్రు బాధలు మరియు ప్రేత పిచాచ ఉన్నవారు మంగళవారం రోజు దుర్గాదేవి యొక్క ఆరాధన చేస్తే శత్రు బాధలు భూత ప్రేత పిచాచ బాధలన్నీ తొలగిపోతాయి ఈరోజు ఈ వీడియోలో దుర్గాదేవి యొక్క శక్తివంతమైన స్తోత్రాన్ని పఠిస్తారు ఈ స్తోత్రాన్ని దుర్గాదేవి యొక్క ఆలయానికి వెళ్ళి ఆలయంలో దుర్గమ్మ తల్లికి ఎనిమిది ప్రదక్షిణాలు చేసి పులిహోరను నైవేద్యంగా సమర్పించి ఈ స్తోత్రాన్ని ఎనిమిది మార్లు పఠిస్తే శత్రుబాధలు భూత ప్రేత పిచాచ బాధలన్నీ తొలగిపోయి ఆనందకరమైన జీవితాన్ని ప్రసాదిస్తుంది దుర్గాదేవి కనుక ఈ స్తోత్రాన్ని పఠించి దుర్గాదేవి అనుగ్రహానికి పాత్రులు దుర్గాం శివాం శాంతి గరిం ब्राह्मणीं ब्राह्मणप्रियां सर्वरोगप्रणेत्रीं च प्रणमामि सदाशिवां मङ्गलां शोभनां शुद्धां निष्कलां परमाङ्कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहाम् ब्रह्मेशविष्णुनमितां प्रणमामि सदा उमां विन्ध्यस्तां विन्द्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारनवतारिणीम् य इदं पठते स्तोत्रं शृणुया द्वापि यो नरा समुक्तः सर्वपापैस्तु मोदते दुर्गया सह इति दुर्गास्तोत्रं सम्पूर्णं दुर्गां शिवां शान्तिकरीं ब्राह्मणीं ब्राह्मणप्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवाम् मङ्गलां शोभनां शुद्धां निष्कलां परमाङ्कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेशविष्णुनमितां प्रणमामि सदा उमां विन्द्यस्तां विद्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारणवतारिणीं य इदं पठते स्तोत्रं शृणुया यो नरा समुक्तः सर्वपापैस्तु मोदते दुर्गया सह इति दुर्गास्तोत्रं सम्पूर्णं दुर्गां शिवां शान्तिकरीं ब्राह्मणीं ब्राह्मणप्रियां सर्वलोकप्रनेत्रीं च प्रणमामि सदाशिवां मङ्गलां शोभनां शुद्धां निष्कलां परमाङ्कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेशविष्णुनमितां प्रणमामि सदा उ मां विन्ध्यस्तां विन्द्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियाम् प्रणतोऽस्मि सदा दुर्गां संसारणवतारिणीं य इदं पठते स्तोत्रं शृणुया यो नरा समुक्तः सर्वपापैस्तु मोदते दुर्गया सह इति दुर्गास्तोत्रं सम्पूर्णं दुर्गां शिवां शान्तिकरीं ब्राह्मणीं ब्राह्मणप्रियाम् सर्वरोगप्रणेत्रीं च प्रणमामि सदाशिवां मङ्गलां शोभनां शुद्धां निष्कलां परमाङ्कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेशविष्णुनवितां प्रणमामि सदा उमां विध्यस्तां विन्द्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां चण्डिकां प्रणमाम्यहम् ईशानमातरं देवि मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारणवतारिणीं य इदं पठते स्तोत्रम् शृणुया द्वापि यो नरा समुक्तः सर्वपापैस्तु मोदते दुर्गया सह इति दुर्गास्तोत्रं सम्पूर्णं दुर्गां शिवां शान्तिकरीं ब्राह्मणीं ब्राह्मणप्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदाशिवां मङ्गलां शोभनां निष्कलां परमाङ्कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेशविष्णुनवितां प्रणमामि सदा उमां विन्ध्यस्तां विद्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमाताञ्च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसार्णवतारिणीं य इदं पठते स्तोत्रं शृणुया द्वापि यो नरा समुक्तः सर्वपापैस्तु मोदते दुर्गया इति दुर्गास्तोत्रं सम्पूर्णं दुर्गां शिवां शान्तिकरीं ब्राह्मणीं ब्राह्मणप्रियां सर्वलोकप्रनेत्रीं च प्रणमामि सदाशिवां मङ्गलां शोभनां शुद्धां निष्कलां परमाङ्कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेशविष्णुनमितां प्रणमामि सदा उमां मां विन्द्यस्तां विन्द्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियाम् प्रणतोऽस्मि सदा दुर्गां संसारणवतारिणीं य इदं पठते स्तोत्रं शृणुया द्वापि यो नरा समुक्तः सर्वपापैस्तु मोदते दुर्गया सह इति दुर्गास्तोत्रं सम्पूर्णं दुर्गां शिवां शान्तिकरीं ब्राह्मणीं ब्राह्मणप्रियाम् सर्वरोगप्रणेत्रीं च प्रणमामि सदाशिवां मङ्गलां शोभनां शुद्धां निष्कलां परमाङ्कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेशविष्णुनवितां प्रणमामि सदा उमां विध्यस्तां विन्द्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां चण्डिकां प्रणमाम्यहम् ईशानमातरं देवि मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारणवतारिणीं य इदं पठते स्तोत्रम् शृणुया द्वापि यो नरा समुक्तः सर्वपापैस्तु मोदते दुर्गया सह इति दुर्गास्तोत्रं सम्पूर्णं दुर्गां शिवां शान्तिकरीं ब्राह्मणीं ब्राह्मणप्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदाशिवां मङ्गलां शोभनां शुद्धाम् निष्कलां परमाङ्कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेशविष्णुनमितां प्रणमामि सदा उमां विन्ध्यस्तां विद्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमाताञ्च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारणवतारिणीं य इदं पठते स्तोत्रं शृणुया यो नरा स मुक्तः सर्वपापैस्तु मोदते दुर्गया सह इति दुर्गास्तोत्रम् सम्पूर्णम्